सर्वेभ्यः नमो नमः। सुसायं च। अद्य ज्योतिषशास्त्रे दशमभावविचारं कुर्मः। तत्र देवालयनगरसभामार्गलयदाससर्वकर्माणि आज्ञालम्बनमेतत्सर्वं चिन्त्यं हि दशमेन। देवालय नगरसभा मार्गलयदास सर्वकर्माणि आज्ञालम्बनम् एतत्सर्वं दशमेन चिन्त्यं हि। देवालयं मन्दिरं नगरं सभाः पुनः मार्गलयः तत्र मार्गे सत्रादिकं दासः भृत्यः पुनः अस्माकं सर्वकर्माणि दशमभावेनैव चिन्त्यानि भवन्ति। चिन्त्यं संक्रमणं लग्नाशयनं हि चतुर्थतः सप्तमेनोपवेशश्च चिन्त्या दशमतस्थितिः। लग्नात् संक्रमणं चतुर्थतः शयनं हि सप्तमेन उपवेशं च चिन्त्यं दशमतः स्थितिः चिन्त्या। हिबुकेनाथः सलिलं नद्यागमनं तु सप्तमेनैव दशमेन वृष्टिपतनं ब्रूयादुदयेन तत्तृतीयम्। हिबुकेन अथः सलिलं सप्तमेन तु नद्यागमनमेव दशमेन वृष्टिपतनम् उदयेन तत्तृतीयं ब्रूयात्। विशेषाः सन्ति भावानां भुक्तिप्रश्ने च भूपतेः ते चाप्यत्र विलिख्यन्ते लग्नाद्या द्वादशक्रमात्। भुक्तिप्रश्ने च भूपतेः भावानां विशेषाः सन्ति ते लग्नाद्याः च द्वादश अत्र क्रमादपि विलिख्यन्ते। मूर्तिरमत्रं भक्ष्यं भोज्यं भोजयित्रभाव उपदंशः सेचनमन्नं सह भुक् पूर्तिकथा शयनमपि विलग्नात्। लग्नात् मूर्तिः अमत्रं भक्ष्यं भोज्यं भोजयितृभावः उपदंशः सेचनम् अन्नं सह भुक्। लग्नात् मूर्तिः अमत्रं भक्ष्यं भोज्यं भोजयितृभावः उपदंशः सेचनम् अन्नं सह भुक् पूर्तिः कथा शयनम् अभिचिन्त्यम् अर्थात् दशमभावेन पूर्तिः भोजनेन अस्माकम् उदरपूर्तिः एव चिन्त्यं भवति। मूर्तिः कोशो धन्विनो वाहनानि मन्त्रः शत्रुन्मार्ग आयुर्मनश्च व्यापारश्च प्राप्तिरप्राप्तिरेवं लग्नात् भावा भूमिभर्तुर्विचिन्त्याः। मूर्तिः कोशः धन्वी वाहनानि मन्त्रः शत्रुः मार्गम् आयुः मनः। पुनरेकवारं प्रथमभावे लग्ने मूर्तिः द्वितीयभावे कोशः तृतीयभावे धन्विनी चतुर्थभावे वाहनानि पञ्चमभावे मन्त्रः षष्ठभावे शत्रुः सप्तमभावे मार्गम्
अष्टमभावे आयुः, नवमभावे मनः, दशमभावे व्यापारः, एकादशतमभावे प्राप्तिः, द्वादशतमभावे अप्राप्तिः। एवं भूमिभर्तुः अर्थात् राजानः भावाः लग्नात् विचिन्त्याः। बाह्याभ्यन्तरभेदात् द्विधा भावाः समीरिताः हीते बाह्याः खलु तन्वाद्याज्ञेयाः पुनरान्तरास्तु कल्याद्याः। तत्र दशमभावे इतोपि उदाहरणसहितेन पश्यामि। दशमभावैः शासनः, मानः, आभूषणं, वस्त्रं, व्यापारः, निद्रा, कृषिः, प्रव्रज्या, कर्म, जीवनं, यशः, विज्ञानं, विद्यानां विचारः करणीयः। एवं च दशमेशे सूर्यः, बुधः, गुरुः, शनिभिः अपि दशमभावविशेषे विचारः करणीयः। कथ्यते यथा लाभेशेन व्ययेशेन त्रिगस्थो निर्बलो यदि दशमेशो भवेद्यस्य अभियोगे धनञ्जयः। दशमेशः निर्बलं स्यात् तर्हि जातकः चञ्चलबुद्धिः, दुराचारी च भवति। बृहस्पतिः, बुधः, शनिः, सूर्यः च बलरहित षष्ठे, अष्टमे, द्वादशतमे स्थाने स्थिते सति जातकः सत्कर्महीनः भवति। दशमभावे मीनराशिः स्यात्। एवं बुधमङ्गलौ तत्स्थाने स्थिते सति जातकः तपस्वी भवति। दर्शयामि। अत्र पश्यतु, दृश्यते वा? अत्र पश्यतु। लग्नम् अत्र अस्ति चेत् इति चिन्तयतु। कुत्रचित् लग्नं भवति चेत् लग्नतः लग्नभावः प्रथमभावः, द्वितीयभावः, तृतीयभावः, चतुर्थभावः, एवं चेत् अत्र दशमभावः भवति। दशमभावे मीनराशिः स्यात्। दशमभावः कुत्र अस्ति? मीनराशौ एव वर्तते। पुनः बुधमङ्गलौ तत्स्थाने, अर्थात् दशमभावे बुधः, मङ्गलः, कुजः च भवति चेत् अस्य कुण्डलिनी कस्य भवति? तपस्वीजनस्य भवति। पुनः दशमेशः बुधः एवं बृहस्पतिः दशमभावे स्थिते सति जातकः पुण्यकार्यशीलः भवति। अत्र पश्यतु किमुक्तमस्ति। अत्र लग्नम् अत्र अस्ति चेत् एवम् अत्र भवति दशमभावः। दशमेशः अत्र कः अस्ति? कुम्भराशिः अस्ति। कुम्भराशौ कस्य सुक्षेत्रं भवति? शनेः। अर्थात् दशमेशः कः? शनिः। शनिः पुनः के बुधः, बृहस्पतिः। बृहस्पतिः नाम गुरुः। दशमेशः बुधः बृहस्पतिः च दशमभावे वर्तते चेत् सः कः भवति? पुण्यकार्यशीलः भवति इत्यर्थः। अनन्तरं दशमेशः स्वराशौ स्यात् तथा शुभग्रहाणां दृष्टिः स्यात्
तर्हि जातकः व्यवसायी भवति। किमुक्तमस्ति? दशमेशः स्वराशौ स्यात्। अत्र पश्यतु, लग्नम् अत्र वर्तते चेत् एवं गत्वा दशमेशः कुत्र भवति? अत्र दशमभावः वृषभराशौ भवति। दशमेशः कः? शुक्रः। वृषभराशिः शुक्रस्य स्वक्षेत्रं भवति। दशमभावे दशमेशः स्यात्, शुक्रः अस्ति। पुनः किं भवति? शुभग्रहाणां दृष्टिः। शुभग्रहाः के? तत्र शुक्रः स्वयमेव शुभग्रहः अस्ति, तत्र चिन्ता नास्ति। इतोपि चन्द्रः, बुधः, तत्र पूर्णदृष्टिः कुत्र भवति? सप्तमराशौ भवति खलु। इतः पश्यतु, 1 2 3 4 5 6 7, अत्र पूर्णदृष्टिः वर्तते। पुनः गुरोः पूर्णदृष्टिः कुत्र कुत्र वर्तते? सप्तमराशौ, तदतिरिच्य पञ्चमराशौ, नवमराशौ च भवति खलु। अत्र पश्यतु, 1 2 3 4 5, पञ्चमराशि अस्ति। अत्रापि पूर्णदृष्टिः भवति, अत्रापि पूर्णदृष्टिः भवति। गुरुः अपि शुभग्रहः वर्तते। अतः शुभग्रहाणां पूर्णदृष्टिः अपि दशमभावे स्यात्। दशमेशः अपि दशमभावे वर्तते चेत् सः कः भवति? व्यवसायी भवति। इतोपि उदाहरणानि अस्ति। दशमेशः एकादशे भावे स्यात्। एवं एकादशेशः, पश्यतु, अत्र दशमस्य ईशः एकादशे, अत्र शुक्रः भवति। अत्र एकादशस्य ईशः बुधः अत्र भवति चेत् सः कः भवति? एकादशेशः दशमभावे स्यात्, अथवा नवमेशः दशमे वा दशमेशः नवमभावे स्यात्। ऑप्शन् द्वयं वर्तते। यदि एकादशेशः दशमभावे स्यात्, दशमेशः एकादशभावे स्यात्, नो चेत् नवमेशः दशमभावे स्यात्। अर्थात् अत्र कुजः अत्र स्यात्, शुक्रः अत्र स्यात् चेदपि किं भवति? तर्हि जातकः श्रीमान् श्रीमान् प्रतापी शासकः लोकमान्यः च भवति। अर्थात् तत्र राजतन्त्रविषये सः प्रवीणः भवति इत्यर्थः। प्रथम चतुर्थ सप्तम दशमस्थाने रविः स्यात्। तत्र कुत्रापि सर्वत्र न भवति। लग्ने वा, चतुर्थभावे वा, सप्तमभावे वा, दशमभावे वा रविः स्यात्। पुनः चन्द्रमाः कुत्र स्यात्? प्रथमभावे, चतुर्थभावे, पञ्चमभावे, सप्तमभावे, नवमभावे वा चन्द्रः स्यात्। प्रथमभावे, चतुर्थभावे वा गुरुः स्यात्। तर्हि राजयोगः भवति। पञ्चमस्थाने गुरुः, एवं दशमस्थाने चन्द्रमा स्यात्। तर्हि जातकः राजा, बुद्धिमान्, तपस्वी वा भवति। कथम्? अत्र पश्यतु, लग्नमत्र चेत् पञ्चमभावे गुरुः स्यात्। पुनः दशमभावे चन्द्रः स्यात्। एवं चेत् अयं कस्य कुण्डलिनी भवति? तपस्वीजनस्य, बुद्धिमतः उत राज्ञः कुण्डलिनी भवति।
दशमभावे शुभग्रहाणां दृष्टिः भूते सति मनुष्यः व्यवसायी भवति। पूर्वमुक्तम्। लग्नचन्द्रमाव इत्यनेन दशमेशगुरोः नवांशे स्यात् तर्हि जातकः अध्यापकः, प्राध्यापकः, पुराणवेत्ता एवं धर्मोपदेशकः च भवति। चन्द्रमसः दशमभावे बुधः शुक्रः स्यात् तर्हि विद्या स्त्री धनैः युक्तः। शनिः इत्यनेन युक्ते सति पुस्तकलेखकः। बृहस्पतिशुक्राभ्यां युक्ते सति समृद्धः। शनियुक्ते सति दृढसङ्कल्पी कलाकारश्च भवति। दशमभावस्य स्वामी लग्ने, एकादशभावस्य स्वामी एकादशभावे तर्हि जातकः कविः भवति। स्वगृही बलवान् मित्रगृही वा उच्चराशेः स्थानेषु स्थितः स्यात्। पञ्चमेशः दशमे एकादशे वा भावे स्थिते सति जातकः संस्कृतज्ञः भवति। एवम् अस्य सारांशः कः? आजीविकाविचारस्य प्रधानभावः वर्तते दशमभावः। अनेनैव सः तस्य जीवनवृत्तिः का भवति इति ज्ञातुं शक्यते। धन्यवादः।